वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरस्थ पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत विभागे आचार्यः अस्मि। अद्य नाज्झलौ इति सूत्रमधिकृत्य पाठः मया प्रस्तूयते। प्रथमतः अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य वदामि। प्रथमतः उपोद्घातः भवति। अनन्तरं सामान्यतः सूत्रस्य अर्थः विव्रियते। विद्यार्थिनां भवतां सर्वेषां सौकर्याय सिद्धान्तकौमुदीम् अनुसृत्य सूत्रस्यास्य कः अवतारिकाग्रन्थः भवति, कथम् अज्झलोः सावर्ण्यनिषेधः भवति, तत्रापि आकारस्य प्रश्लेषात् आकारस्य हकारस्य च कथं सावर्ण्यं निषिद्धं भवति तद्विव्रियते। अस्मिन् सूत्रभाष्ये अज्झलोः प्रतिषेधे शकारप्रतिषेधो अज्झल्त्वात् इति वार्तिकमधिकृत्य उच्यते। शकारयोः मिथः सवर्णसंज्ञानिषेधः प्रसज्यते। शकारस्य शकारेण साकं सवर्णसंज्ञानिषेधः प्रसज्यते। तस्मिन् सवर्णसंज्ञानिषेधप्रसङ्गे यः दोषः सः उद्भाव्यते। कः दोषः इत्युक्तौ परशतानि कार्याणि इत्यत्र झरोझरि सवर्णे इति सूत्रेण मध्यशकारस्य लोपो न स्यात् इति अंशः प्रस्तूयते। तदेव वार्तिकरीत्या उच्यते तत्र सवर्णलोपे दोषः इति। तत्र समाधानम् इदमुक्तं सिद्धमनच्त्वात् एकं वार्तिकं, वाक्यापरिसमाप्तेर्वा इति द्वितीयं वार्तिकम्। अनन्तरम् अज्झलोः प्रतिषेधे शकारप्रतिषेधो अज्झल्त्वात् इति वार्तिकस्य महाभाष्ये यदन्यद् व्याख्यानं कृतं तदधिकृत्यापि मया अन्ते प्रस्तूयते। एते पाठस्य मुख्याः अंशाः भवन्ति। इदानीं सिद्धान्तकौमुदीरीत्या नाज्झलौ इति सूत्रस्य अर्थः विव्रियते। तत्र अस्माभिः एवं पदच्छेदः क्रियते, न आज्झलौ इति। आ सहितः अच्, आच्। शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसंख्यानम् इति वार्तिकेन समासे उत्तरपदलोपे तत्र किं भवति, आच् इति भवति। आ सहितः अच्, आच्। यथा शाकप्रियः पार्थिवः शाकपार्थिवः भवति, एवमेव आ सहितः अच्, आच्। आच् च हल् च आज्झलौ इति। तत्र अस्य सूत्रस्य अवतारिकारूपेण ग्रन्थः प्रवृत्तः अकारहकारयोः इकारशकारयोः एवं रीत्या अवतारिकाग्रन्थः प्रवृत्तः। नाम एकं स्वीक्रियते, अकारहकारयोः स्थानप्रयत्नसाम्यात् सवर्णसंज्ञा प्रसक्ता, सा च सवर्णसंज्ञा नाज्झलौ इति सूत्रेण निषिध्यते इत्युच्यते। तस्मिन् पुनः तस्य पाठस्य निरूपणावसरे पुनः विवरणं मया दीयते। अनन्तरम् अज्झलोः प्रतिषेधे शकारप्रतिषेधो अज्झल्त्वात् इति वार्तिकम् आरब्धं। तत्र एवं वर्तते, इकारेण यथा स्वदीर्घानां
ईकारादीनां ग्रहणं भवति तथैव षकारस्यापि ग्रहणं भवति। कुतः? स्थानप्रयत्नयोः साम्यात्। इचुयशानां तालु इति इकार षकारयोः स्थान साम्यमस्ति, विवृतमूष्मणां स्वराणां च इति विवृतप्रयत्नसाम्यमपि अस्ति। एवञ्च इकारेण ईकारादीनां ग्रहणे यथा ईकारादीनाम् अच्त्वं सिद्धं भवति, एवमेव इकारेण षकारस्य ग्रहणे षकारस्यापि अच्त्वं भवति। हल्षु उपदेशात् हल्त्वमपि भवति। एवञ्च अझल्त्वम् आगतं षकारद्वयस्य इति कृत्वा षकारस्य षकारेण सवर्णसंज्ञानिषेधः प्रसज्यते इति दोषः प्रसक्तः। तत्र सवर्णलोपे दोषः इति परशतानि कार्याणि इत्यत्र मध्यषकारस्य लोपः न प्रसज्येत इति दोषः प्रस्तुतः। तस्मिन् पाठ्यनिरूपणे पुनरेकवारम् अहं तस्मिन् सन्दर्भे वदिष्यामि। तत्र समाधानतया इदमुक्तं सिद्धमनच्त्वात्। इकारस्य षकारस्य च प्रयत्नभेदात् सवर्णसंज्ञा नास्ति। इकारेण षकारस्य अग्रहणात् अच्त्वं नास्ति इत्युक्तम्। तत्र विवृतमूष्मणां स्वराणां च इति पठ्यते अस्माभिः। वस्तुतः ईषद्विवृतमूष्मणां विवृतं स्वराणाम् इति। ऊष्मणाम् ईषद्विवृतम् उक्तं, स्वराणां विवृतम् उक्तम्। अतः प्रयत्नभेदात् इकारेण षकारस्य ग्रहणं न भवति। अतः अच्त्वं नास्ति, षकारस्य केवलं हल्त्वमेव अस्ति। नाझ्झलौ इति निषेधः न प्रवर्तते इत्युक्तम्। अतः नाझ्झलौ इति निषेधप्रसक्तिः षकारद्वयस्य नास्ति इति प्रतिपादितम्। अनन्तरम् अन्यत् समाधानमुक्तं वाक्यापरिसमाप्तेर्वा इति। तत्र वाक्यापरिसमाप्तिन्यायः अस्मिन् व्याकरणशास्त्रे प्रस्तुतः भवति। वर्णानाम् उपदेशस्तावत् उपदेशोत्तरकाला इत्संज्ञा, इत्संज्ञोत्तरकालः प्रत्याहारः, प्रत्याहारोत्तरकाला सवर्णसंज्ञा इत्येवं रीत्या वाक्यापरिसमाप्तिन्यायेन नाझ्झलौ इति सूत्रसमये इकारेण ईकारादीनामपि ग्रहणं नास्ति, षकारस्यापि ग्रहणं नास्ति। यतः अणिदित्सवर्णस्य च प्रत्ययः इति सूत्रस्य अनिष्पत्तेः इति तत्र प्रदर्श्यते। अतः षकारस्य अच्त्वं प्रतिपादयितुं न शक्यते, केवलं हल्त्वमेव अस्ति। नाझ्झलौ इति निषेधस्य प्रसङ्गः नास्ति। अनन्तरं वाक्यापरिसमाप्तेर्वा इति इत्यस्य व्याख्यानान्तरं नाम वस्तुतः अझ्झलोः प्रतिषेधे इति यद् वार्तिकम् आरब्धं तस्य वार्तिकस्य अथवा तद्वार्तिकम् आरभ्य पुनः अन्यादृशं व्याख्यानं कृतं वर्तते महाभाष्ये। तद् विव्रियते। नाम तस्य व्याख्यानस्य अयमेव विशेषः, वाक्यापरिसमाप्तिन्यायेनैव अनच्त्वं साध्यते न तु प्रयत्नभेदेन इति। तदानीं वाक्यापरिसमाप्तेर्वा इति वाकारः कथं, यदि हेतुद्वयं भवति तदानीं द्वितीयहेतौ वाकारः प्रयोक्तुं शक्यते। यदा एक एव हेतुः तदा वाकारः कथं वा भवेत्, कथं वा युज्येत इत्युक्तौ वाकारप्रयोजनम् अस्मिन् पाठ्यांशे निरूप्यते। अन्ततः यथा भेदः तथास्तु इति समाधानभाष्यमपि विव्रियते। प्रथमतः नाझ्झलौ इति सूत्रस्य सामान्यरूपेण अर्थः विव्रियते भवतां सर्वेषां सौकर्याय। तत्र भवन्तः जानन्ति, तत्र सिद्धान्तकौमुद्याम् अवतारिकाग्रन्थः अकारहकारयोः इकारशकारयोः ऋकारशकारयोः लुकारसकारयोश्च मिधः सावर्ण्ये प्राप्ते इति अवतारिकाग्रन्थः अस्ति।
तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण ययोः वर्णयोः स्थानप्रयत्नसाम्यं भवति तयोः वर्णयोः परस्परं सवर्णसंज्ञा विहिता। तत्र अकारहकारयोः अकुहविसर्जनीयानां कण्ठः इति उक्त्या कण्ठस्थानसाम्यमस्ति। एवं विवृतम् ऊष्मणां स्वराणां च इत्युक्त्या तत्र विवृतरूप आभ्यन्तरप्रयत्नसाम्यमप्यस्ति। एवञ्च अकारहकारयोः सवर्णसंज्ञा प्राप्नोति। एवम् इकारशकारयोः इकारस्य शकारस्य च इचुयशानान्तालु इति तालुस्थानसाम्यमस्ति। एवं विवृतरूप आभ्यन्तरप्रयत्नसाम्यमप्यस्ति। अतः इकारशकारयोः सवर्णसंज्ञा प्राप्नोति। एवं ऋकारशकारयोः ऋटुरषाणां मूर्धा इत्युक्त्या मूर्धस्थानसाम्यात् एवं आभ्यन्तरप्रयत्न विवृतरूप आभ्यन्तरप्रयत्नसाम्याच्च तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण ऋकारशकारयोः सवर्णसंज्ञा प्राप्नोति। एवं लुकारसकारयोः तत्रापि स्थान साम्यमस्ति लुतुलसानान्दन्ताः इत्युक्त्या। एवं विवृतरूप आभ्यन्तरप्रयत्नसाम्यमप्यस्ति। कुतः सवर्णसंज्ञा न भवति? सवर्णसंज्ञायां को दोषः? एकम् उदाहरणम् अहं दास्यामि। अकारहकारयोः सवर्णसंज्ञायां दधि हरति इत्यत्र दधि अत्र इत्युक्तौ भवन्तः जानन्ति इको एणिचि सूत्रेण अनादेशः भवति। इकारस्य अकारे अचिपरे इको एणिचि इति सूत्रेण यणादेशे दध्यत्र इति रूपं भवति। एवमेव दधि हरति इत्यत्रापि अकारस्य हकारस्य च सवर्णसंज्ञायां तत्रापि अच्पर्कत्वात् अकारेण हकारस्यापि ग्रहणात् अच्पर्कत्वात् इको एणिचि इति सूत्रेण यणादेशः प्राप्नोति। अतः नाझ्झलौ इति सूत्रम् आरब्धम्। नाझ्झलौ इति सूत्रस्य अयं पदच्छेदः न आझ्झलौ इति। अहं प्रथमतः एव उक्तवान् सिद्धान्तकौमुदीरीत्या पदच्छेदः क्रियते न आझ्झलौ इति। आसहितः अच् आच् शाकपार्थिवादित्वात् समासः आच् च हल् च आझ्झलौ। अच् हल् एतौ मिधः सवर्णौ नस्तः। आकारसहितः अच् हल् च एतौ मिधः सवर्णौ नस्तः। इदानीम् अकारहकारयोः सवर्णसंज्ञा न भवति। अकारः अच् हकारः हल् एतयोः सवर्णसंज्ञा न भवति। अतः दधिहरति इत्यादौ तत्तत् कार्याणि न प्रवर्तन्ते। इदमपि अत्र संभावनीयम्। आकारप्रश्लेषात् आकारस्य हकारस्यापि सवर्णसंज्ञा न भवति। कुतः अयं प्रश्लेषः कर्तव्यः इत्युक्तौ नाझ्झलौ इति सूत्रारम्भकाले अणुदिस्सवर्णस्य च प्रत्ययः इति ग्रहणकशास्त्रस्य निष्पत्तेः अकारेण अच् प्रत्याहारान्तर्गत अकारेण अकार एव गृह्यते, आकारः न गृह्यते। अतः अकारहकारयोः सवर्णसंज्ञा मास्तु आकारहकारयोः सवर्णसंज्ञा कुतो न भवति? तदानीं हकारस्य विहितं ढत्वं आकारस्य कुतो न भवति? विश्वपाभिः च दृढत्वं कुतो न भवति इत्याशङ्कावारणार्थं तत्रापि आकारः प्रश्लिष्टः, सूत्रे आकारः प्रश्लिष्टः। अतः आकारस्य हलश्च सवर्णसंज्ञा न भवति। अतः आकारस्य हकारस्य च सवर्णसंज्ञा न भवति। विश्वपाभिः च तृणदोषः इति। एतावत्पर्यन्तं सिद्धान्तकौमुदीरीत्या मया सूत्रं व्याख्यातम्। नाझ्झलौ इति अस्य सूत्रस्य
भाष्यस्य आरंभे इदं वार्तिकं प्रवृत्तं वर्तते। अज्झलोः प्रतिषेधे षकारप्रतिषेधो अज्झल्त्वात् इति। अज्झलोः प्रतिषेधे अचः हलश्च परस्परं सवर्णसंज्ञा प्रतिषेधे षकारप्रतिषेधः षकारस्य षकारेण सवर्णसंज्ञा प्रतिषेधः प्राप्नोति। कुतः? अज्झल्त्वात् अच्त्वात् हल्त्वात् च इति वार्तिकस्य अर्थः। इदानीं नाज्झलौ इति सूत्रस्य अर्थः एवं विवृतः। अचः हलश्च परस्परं सवर्णसंज्ञा न भवति इति। इदानीं नाज्झलौ इति सूत्रे अच् प्रत्याहारान्तर्गतः इकारः। स च इकारः यथा ईकारादीन् स्वसवर्णान् अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण गृह्णाति, एवमेव तेनैव ग्रहणकशास्त्रेण इकारः षकारं गृह्णीयात्। एवञ्च इकारेण गृहीताः ईकारादयः यथा अचः भवन्ति, एवमेव इकारेण गृहीतः षकारः अपि अच् भवति। एवञ्च षकारस्य अच्त्वम् आगतम्। एवमेव हल्षु षकारस्य उपदेशात् हल्त्वमपि वर्तते। एवञ्च एकस्य षकारस्य अच्त्वात् हल्त्वाच्च षकारस्य षकारेण नाज्झलौ इति सूत्रेण सवर्णसंज्ञा प्रतिषेधः प्रसज्यते। अतः नाज्झलाविति षकारस्य षकारेण सवर्णसंज्ञा निषेध प्रसंगे किं कर्तव्यम्? अनिष्टं प्राप्नोति इति पूर्वपक्षः आगतः। तत्र सवर्णलोपे दोषः। पूर्ववार्तिके किमुक्तम्? अज्झलोः प्रतिषेधे षकारप्रतिषेधः इत्युक्तम्। षकारस्य षकारेणापि सवर्णसंज्ञा प्रतिषेधः अनेन सूत्रेण प्राप्नोति इति। तत्र को दोषः? षकारस्य षकारेण सवर्णसंज्ञा निषेधे को दोषः इत्युक्तौ अनेन वार्तिकेन उच्यते। परशतानि इत्यत्र षकारलोपो न स्यात् इति। शतात् पराणि इति विग्रहे कर्तृकरणे कृताबहुळम् इति बहुलग्रहणात् समासः इति एकः पक्षः, बाहुळकस्य अगतिकगतित्वात् मयूरव्यंसकादयश्च इति सूत्रेण समासः इति अपरः पक्षः भवतु। शतात् पराणि इत्यर्थे परशत इति स्थिते परशब्दस्य पारस्कर प्रभृतीनि च संज्ञायामिति परशब्दस्य ससृट्कत्वे तत्र परशुशत इति जाते अनचिचा इति सूत्रेण अचः परस्य यरः षकारस्य द्वित्वे परशुशत इति जाते। इदानीं झरोझरि सवर्णे इति सूत्रेण मध्यषकारस्य लोपेन भाव्यम्। झरोझरि सवर्णे इति सूत्रस्य अयमर्थः हलः परस्य झरः लोपो वा स्यात् सवर्णे झरि इति। हल् इत्युक्तौ परश् इत्यत्र वर्तमानः
शकारः। तस्मात् परः झर् इत्युक्तौ द्वितीयशकारः, तस्मात् परः सवर्णझर् इत्युक्तौ तृतीयशकारः इति वक्तव्यम्। तस्मिन् परे झरोझरि सवर्णे सूत्रेण मध्यशकारस्य लोपे परश्शतानि इति रूपं सिद्ध्यति। परन्तु अज्झलोः प्रतिषेधे इति वार्तिकोक्तरीत्या शकारस्य शकारेण सवर्णसंज्ञा प्रतिषेधे शकारयोः परस्परं सवर्णसंज्ञा नास्ति। एवञ्च हलः परस्य झरः सवर्णझर्परकत्वाभावात् झरोझरि सवर्णे सूत्रेण लोपः न प्राप्नोति। अयं दोषः। अत्र किञ्चित् इदम् अस्माभिः आलोचनीयम्। अस्माभिः किमुच्यते, शकारः अच् भवति किल, शकारस्य अच्त्वं वर्तते इति किल अस्माभिरुच्यते। तदानीं परशु शता इत्यवस्थायां द्वितीयस्य शकारस्य अच्त्वात् अनचिजा इति निषेधः कुतो न प्रवर्तते इति, अथवा शरोचि इति द्वित्वनिषेधः कुतो न प्रवर्तते इति। परन्तु तस्मिन् सूत्रकाले नाज्झलौ इति निषेधप्रवृत्त्या अज्झलोः सावर्ण्याभावात् इकारेण शकारस्य ग्रहणं नास्ति इति संभावनीयम्। इदानीं परश्शतानि इत्यत्र शकारस्य शकारेण साकं सवर्णसंज्ञानिषेधे द्वितीयशकारस्य लोपः न प्राप्नोति इति दोषः उक्तः किल। तत्र समाधानरूपतया इदं वार्तिकं प्रवृत्तं सिद्धमनच्त्वात् इति। शकारस्य अनच्त्वात् सिद्धं नाम अयं प्रयोगः सिद्ध्यति। अनच्त्वात् अच्त्वाभावात् इत्यर्थः। इकारस्य शकारस्य च सवर्णसंज्ञायां सत्याम् इकारेण शकारस्य ग्रहणं भवेत्, तदानीं शकारस्य अच्त्वं संभाव्येत। परन्तु इकारस्य शकारस्य च सवर्णसंज्ञैव नास्ति। कुतः? प्रयत्नभेदात्। तत्र अस्माभिः आभ्यन्तरप्रयत्ननिरूपणावसरे एवं पठ्यते। तत्र स्पृष्टं प्रयतनं स्पर्शानाम् ईषत् स्पृष्टमन्तस्थानां विवृतमूष्मणां स्वराणाञ्च इति पठ्यते। वस्तुतः तत्र अन्यादृशः पाठः अस्ति। विवृतमूष्मणां स्वराणाञ्च इत्यत्र ईषद्विवृतम् ऊष्मणां विवृतं स्वराणाम् इति। एवञ्च इदानीम् इकारस्य कः प्रयत्नः? विवृतप्रयत्नः। शकारस्य कः प्रयत्नः? ईषद्विवृतप्रयत्नः। एवञ्च प्रयत्नभेदः अस्ति, प्रयत्नैक्यं नास्ति। तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण ययोः वर्णयोः स्थानस्य प्रयत्नस्य च ऐक्यं वर्तते, तयोरेव वर्णयोः सवर्णसंज्ञा विहिता। इदानीम् इकारशकारयोः स्थानसाम्येपि प्रयत्नसाम्याभावात् सवर्णसंज्ञैव न प्रवर्तते। अतः यथा अणुदित्सवर्णस्य च प्रत्ययः इति ग्रहणकशास्त्रेण इकारेण शकारस्य ग्रहणं नास्ति सवर्णत्वाभावात्। यदा इकारेण शकारस्य ग्रहणं नास्ति तदा शकारः कथम् अच् भवेत्?
इकारेण ईकारादयः गृह्यन्ते इति कृत्वा यथा इकारस्य अच्त्वम् एवं ईकारादीनामपि अच्त्वं वर्तते, परन्तु इकारेण शकारस्य ग्रहणं नास्ति इति कृत्वा शकारस्य अच्त्वं संभावयितुं न शक्यते। एवञ्च शकारः अच् कदापि न भवति, केवलं हलेव भवति। एवञ्च शकारस्य शकारेण साकं न झलौ इति सूत्रेण सवर्णसंज्ञायाः निषेधस्य प्राप्तिः नास्ति। इदमत्र अस्माभिः संभावनीयम्। अनेन प्रयत्नभेदरूपव्याख्यानेन सूत्रप्रत्याख्यानमेव सूचितम् इति। नाझलौ इति वस्तुतः सूत्रमेव नावश्यकम् इति, यतः अचां हलाञ्च प्रयत्नभेदात् इति। सिद्धमनच्त्वात् इति एकं वार्तिकं समाधानरूपतया उक्तम्। इदानीं वाक्यापरिसमाप्तेर्वा इति अन्यत् समाधानम् इदानीं प्रस्तूयते। वाक्यापरिसमाप्तिन्यायेन इष्टसिद्धिः नाम शकारस्य शकारेण सवर्णसंज्ञाप्रतिषेधः न प्रवर्तते इति, सवर्णसंज्ञैव भवति इति। वाक्यापरिसमाप्तिन्यायः कः इति अस्माभिः ज्ञातव्यम्। वर्णानाम् उपदेशस्तावतु उपदेशोत्तरकाला इत्संज्ञा, इत्संज्ञोत्तरकालः प्रत्याहारः, प्रत्याहारोत्तरकाला सवर्णसंज्ञा, सवर्णसंज्ञोत्तरकालं सवर्णग्रहणम्। एतेन समुदितेन अन्यत्र सवर्णानां ग्रहणं भवति, न स्वस्मिन् न स्वाङ्गे इति अयं वाक्यापरिसमाप्तिन्यायः। प्रथमतः वर्णानाम् उपदेशः भवति। उपदेशकालोत्तरं तेषां वर्णानां हलन्त्यम् उपदेशे जनुनासिकयितु इत्यादि सूत्रैः इत्संज्ञा प्रवर्तते। इत्संज्ञोत्तरकालम् आदिरन्त्येन सहेता इति सूत्रेण प्रत्याहाराः अजादिप्रत्याहाराः सिद्धाः भवन्ति। प्रत्याहारोत्तरकालं तुल्यास्य प्रयत्नं सवर्णम् इति सवर्णसंज्ञा प्रवर्तते। सवर्णसंज्ञोत्तरकालम् अणुदित् सवर्णस्य च प्रत्ययः इति सवर्णग्रहणं भवति। अत्र एकं मनसि स्थापनीयं। मया किमुक्तं? प्रत्याहारोत्तरकाला सवर्णसंज्ञा इति। सवर्णसंज्ञा इत्युक्तौ तुल्यास्य प्रयत्नं सवर्णम् इति सवर्णसंज्ञा मया उक्ता। अत्र अन्योपि विशेषः मया वक्तव्यः। नाझलौ इति तत् अपवादशास्त्रं परित्यज्य तुल्यास्य प्रयत्नं सवर्णम् इति सवर्णसंज्ञा भवति इति अस्माभिः मनसि ध्यातव्यम्। तादृश प्रतिषेधशास्त्र युक्त तुल्यास्य प्रयत्नं सवर्णम् इति या सवर्णसंज्ञा तत् समनन्तरकालम् अणुदित् सवर्णस्य च प्रत्ययः इति ग्रहणकशास्त्रस्य प्रवृत्तिः। एतेन समुदितेन अन्यत्र सवर्णानाम् अकस्सवर्णे दीर्घः इत्यादि शास्त्रेषु सवर्णानां ग्रहणं भवति। न स्वस्मिन् न स्वाङ्गे। न ग्रहणकशास्त्रे सवर्णानां ग्रहणं भवति, न स्वाङ्गे प्रत्याहारकाले वा प्रत्याहारोत्तरकाले वा यत्र कुत्रापि स्वाङ्गे सवर्णानां ग्रहणं न भवति। इदानीं किम् आगतं? नाझलौ इति सूत्रे अच्पदेन इकारः अच् प्रत्याहारान्तर्गतवर्णाः इत्युक्तौ
आ ई उ इत्यादयः वर्णाः। एतैः वर्णैः स्वसवर्णानां ग्रहणं नास्ति। इकारस्य इकारेण ईकारस्यापि ग्रहणं नास्ति, षकारस्यापि ग्रहणं नास्ति। यतः एतावत्पर्यन्तं ग्रहणकशास्त्रस्य अनिष्पत्तेः। अतः किमागतम्? इकारेण षकारस्य ग्रहणं नास्ति इत्युक्तौ षकारः अच् न भवति, षकारस्य अच्त्वं नास्ति, केवलं हल्षु उपदेशात् हल्त्वमेव वर्तते। अतः षकारस्य षकारेण नाच्छलोविति सूत्रेण सवर्णसंज्ञानिषेध प्रसक्तिः नास्ति। इदमत्र भावनीयं। सत्यं भोः, सवर्णसंज्ञानिषेध प्रसक्तिः नास्ति, सवर्णसंज्ञे षकारयोः सवर्णसंज्ञे एव वर्तते। अतः परशतानि कार्याणि इत्यत्र मध्यषकारस्य सवर्णझर् परकत्वात् झरोझरि सवर्णे इति सूत्रेण लोपः सिद्ध्यति इति सत्यम्। तस्मिन् सूत्रे नाच्छलोविति सूत्रे यथा इकारः षकारं न गृह्णाति, एवं ईकारमपि न गृह्णीयात्। एवञ्च तत्र ईकारस्य हलश्च सवर्णसंज्ञा न निषिद्धा। अर्थात् ईकारस्य षकारस्य च सवर्णसंज्ञा वर्तते एव। यथा षकारद्वयस्य सवर्णसंज्ञा वर्तते, एवं ईकारषकारयोरपि सवर्णसंज्ञा वर्तते एव। इकारषकारयोस्तु सवर्णसंज्ञा मास्तु अच् प्रत्याहारे इकारस्य श्रवणात्, इकारेण ईकारस्य ग्रहणात् ग्रहणकशास्त्रस्य अनिष्पत्तेः ईकारषकारयोः सवर्णसंज्ञा निषेधः न प्रवर्तते, सवर्णसंज्ञा अस्ति। एवञ्च कुमारी शेते इत्यत्र अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घः कुतो न भवति इति प्रश्नस्तु वर्तते। तस्य दोषस्य वारणार्थमेव अकस्सवर्णे दीर्घः इति सूत्रे अचि इति पदम् अनुवर्तते। सवर्णे अचि परे इति अर्थः विव्रियते। इदानीम् अकः ईकारस्य सवर्णाक्षरपरकत्वेपि सवर्णाच् परकत्वाभावात् सवर्णदीर्घस्य आपत्तिः नास्ति। एवञ्च षकारयोः सवर्णसंज्ञा प्रतिषेधः यथा न प्रवर्तते तथा साधयितुं समाधानद्वयम् उक्तम्। अस्मिन् व्याख्याने एकं समाधानं सिद्धमनच्त्वात् इति, नाम प्रयत्नभेदेन षकारस्य अनच्त्वं साधितं, द्वितीयसमाधानेन वाक्यापरिसमाप्तिन्यायेन षकारस्य अनच्त्वं साधितम्। अतः न कोऽपि दोषः, षकारद्वयस्य परस्परं सवर्णसंज्ञा सिद्ध्यति। परशतानि कार्याणि इत्यत्र झरोझरि सवर्णे इति लोपप्राप्तौ न कापि हानिः। इदानीं नाच्छलौ इति सूत्रव्याख्यानसन्दर्भे अन्यः विषयः इदानीं प्रस्तूयते। ग्रहणकशास्त्रं नाम अणुदित्सवर्णस्य च प्रत्ययः इति शास्त्रं कुत्र प्रवर्तते कुत्र न प्रवर्तते इति विवेचनं क्रियते। इदानीम् अस्माभिः किमुक्तं?
नाच्छलो इति सूत्रे अच् प्रत्याहारान्तर्गतः इकारः शकारं न गृह्णाति, शकारस्य अचित्वं न भवति, शकारद्वयस्य नाच्छलो इति प्रतिषेधः न प्रवर्तते इति। एवमेव इकारः ईकारमपि न गृह्णीयात्। कुत्र? अकः सवर्णे दीर्घः इति सूत्रेण अकः सवर्णे अचिपरे दीर्घः विधीयते। तत्र अक् प्रत्याहारान्तर्गत इकारः कथम् ईकारं गृह्णीयात्? एवं अच् प्रत्याहारान्तर्गतः इकारः कथम् ईकारं गृह्णीयात्? एवञ्च कुमारी ईहते इत्यत्र अकः सवर्णाच् परकत्वाभावात् कथं दीर्घः भवति? अगपि नास्ति अजपि नास्ति इत्युक्तौ इदं समाधानम्। अयि भोः, इदम् अणुदित् सवर्णस्य च प्रत्ययः इति शास्त्रं नाच्छलौ इति सूत्रकाले नास्ति इति कृत्वा तत्र न प्रवर्तते, तदङ्गीकर्तव्यम्। अत एव अज्झलोः प्रतिषेधे अच् प्रत्याहारान्तर्गत अकारादिवर्णैः स्वसवर्णानां ग्रहणं नास्ति। अत एव प्रत्याहारान्तर्गतवर्णानां हलाञ्च सवर्णसंज्ञा निषिध्यते। परन्तु अकसवर्णे दीर्घः इति सूत्रकाले वाक्यपरिसमाप्तिः वर्तते इति कृत्वा तस्मिन् सूत्रे अणुदित् सवर्णस्य च प्रत्ययः इति शास्त्रप्रवृत्तौ न किञ्चित् बाधकम्। अक् प्रत्याहारेण स्वसवर्णानां ग्रहणम्, अच् प्रत्याहारेण स्वसवर्णानां ग्रहणम्। अतः कुमारी ईहते इत्यत्र अकसवर्णे दीर्घः इति सवर्णदीर्घः प्रवर्तते एव, न कश्चन दोषः। अज्झलोः प्रतिषेधे शकारप्रतिषेधो अज्झल्त्वात् इति भाष्यस्य एकविधं व्याख्यानम् अस्माभिः स्वीकृतम्। अन्यादृशमपि व्याख्यानं भाष्ये वर्तते। अज्झलोः प्रतिषेधे शकारप्रतिषेधो अज्झल्त्वात् इत्यारभ्य सिद्धमनच्त्वात् इति समाधानं दृश्यते। तत्र अनच्त्वे को हेतुः इत्युक्तौ पूर्वव्याख्याने प्रयत्नभेदः प्रदर्शितः। तत्र शकारस्य ईषद्विवृतं प्रयत्नः, इकारस्य विवृतं प्रयत्नः। अतः प्रयत्नभेदात् इकारस्य शकारस्य च सवर्णसंज्ञैव नास्ति, इकारेण शकारस्य ग्रहणप्रसक्तिरेव नास्ति, शकारस्य अच्त्वप्रसक्तिरेव नास्ति, अज्झल्त्वाभावात् नाज्झलौ इति निषेधप्रसक्तिरपि नास्ति इति। परन्तु अस्मिन् व्याख्याने सिद्धमनच्त्वात् इत्यत्र अनच्त्वे को हेतुः? वाक्यापरिसमाप्तेर्वा इति वाक्यापरिसमाप्तिरेव हेतुः। वाक्यापरिसमाप्तिन्यायेन नाच्छलौ इति सूत्रकाले ग्रहणकशास्त्रस्य अनिष्पत्तेः ग्रहणकशास्त्रेण तत्र इकारेण शकारस्य ग्रहणं न संभवति इति उक्तम्। एवञ्च समाधानं संपन्नं भवति, परशतानीतिरूपं सिद्ध्यति, शकारयोः सवर्णसंज्ञा सिद्ध्यति। परन्तु वाक्यापरिसमाप्तेर्वा इति वाकारः कथं समर्थितः भवति इति। तत्र हेतुद्वये द्वितीयहेतोः प्रदर्शनकाले वाकारः समर्थयितुं शक्यते, यदा एक एव हेतुः कथं वाकारः समर्थ्यते इति। तत्र सवर्णसंज्ञा अस्तु वा मास्तु वा इति सवर्णसंज्ञायां सत्याम् असत्याञ्च भेदो नास्ति इति प्रदर्शनार्थमेव वाकारः इति अस्माभिः संभावनीयम्। नाज्झलौ इति निषेधः प्रवर्तताम्,
सवर्णसंज्ञा मास्तु तथापि न दोषः, भेदः नास्ति। अयि भोः भेदः नास्ति इति कथं वक्तुं शक्यते? परश्शतानि इत्यत्र सवर्णसंज्ञायाः अभावे झरोझरि सवर्णे इति सूत्रेण लोपः न प्रवर्तते, शकारत्रय विशिष्टं रूपं भवति। सवर्णसंज्ञायां सत्यां झरोझरि सवर्णे इति सूत्रेण लोपे शकारद्वय विशिष्टं रूपं भवति। कुतः भेदः नास्ति इति भवद्भिरुच्यते? इत्युक्तौ लोपस्य अभावेपि शकारद्वय विशिष्टं रूपं भवत्येव। कुतः? द्वित्वस्य विकल्पत्वात्। अनचिचायि सूत्रेण द्वित्वं विकल्पेन भवति, अतः शकारद्वय विशिष्टं रूपं भवत्येव। अस्मिन् सन्दर्भे भाष्यकारैः एवम् उक्तं यथा भेदः तथा अस्तु इति। यथा भेदः तथा अस्तु इति अयम् अभिप्रायः। अनचिचा इति सूत्रेण विधीयमानं द्वित्वं वैकल्पिकं। यरोनुनासिकेऽनुनासिको वा इति सूत्रात् वा इत्यनुवृत्तेः। एवं झरोझरि सवर्णे इति सूत्रेण विधीयमानः लोपोऽपि वैकल्पिकः झयोः अन्यतरस्यामिति सूत्रात् अन्यतरस्यामित्यनुवृत्तेः। अतः शास्त्रद्वयस्यापि वैकल्पिकत्वात् न कोऽपि दोषः न कोऽपि भेदः इति अस्य समाधानभाष्यस्य अभिप्रायः। एवञ्च वाक्यापरिसमाप्तिन्यायेन नाझ्झलौ इति सूत्रे इकारेण शकारस्य ग्रहणं न भवति, शकारस्य अच्त्वं न भवति, केवलं हल्त्वमेव भवति। द्वयोः शकारयोः नाझ्झलौ इति निषेधः न प्रवर्तते, सवर्णसंज्ञा वर्तते एव। शकारद्वयस्य सवर्णसंज्ञा वर्तते एव। परश्शतानि कार्याणि इत्यादि रूपाणि सिद्ध्यन्त्येव इति इदं सूत्रं सम्पन्नम्।